भारते देशे पुरा सर्वे विद्वांसः, सर्वे वैज्ञानिकाः, प्रज्ञावन्तः सर्वे अहन्तां सर्वथा निहन्तुमेव प्रयतन्ते। अस्माकम् आलयेषु अद्भुताः शिल्पाः वयं साधारणतया पश्यामः, किन्तु यथा विदेशे वर्तमानासु शिल्पासु तत् कर्तुः नाम उल्लिखितं वर्तते। उदाहरणार्थं डेविड् इति शिल्पे मिकेलाङ्गलो इति नाम तत्र विलिखितं। सः एव कर्ता इति विश्रुतो वर्तते अधुनापि। किन्तु भारतीयानां शिल्पानां बहुधा कर्तारः के इति नैव जानीमः, यतोहि अत्र भारते पौराणिकाः पुरुषाः कर्तुः प्रामुख्यं नैव भजन्ते। कलाकाराः अपि कलाया एव प्रामुख्यं व्यगणयन्। तथैव कवितायामपि कोटिसंख्याकानि काव्यान्यासन् नाटकरूपेण, गद्यरूपेण, पद्यरूपेण च शास्त्रकृतयोपि अनेकाः वर्तन्ते, यासु विरलाः एव अस्माभिर्लब्धा अधुना, परन्तु अनेकासां कर्तारः एव के इति नैव विद्मः। यदि कर्तुः विवरं जानीमः, तथापि कर्तुर्नाम यदि जानीमः, तस्य जात्यादि विवरणं नैव कृतं क्वचित् कविना वा अन्यैर्जनैर्वा। अतः कालिदासादयो महान्तोऽपि कवयः कुत्र अजायन्त, केभ्यः विद्यामलभन्त इत्यादयो विषयाः स्फुटतया अविज्ञाता एव। भारविः इति विश्रुतः कविरेकः आसीत्, यस्य किरातार्जुनीयम् इति एकं काव्यम् इदानीं प्राप्यते। तस्य तदेकः एव एकैव घटना लब्धा इदानीं। तस्यापि नाम अन्तरा इतरा विषया न श्रुताः। कविनापि न क्वचित् ते प्रदर्शिताः। अतः सः कस्मिन् काले अजीवत्, कयोः पुत्रः सः, अन्यानि कवितानि कानि तेन विरचितानि इत्येवं न किमपि विदितं। किन्तु तस्य एका कथा सर्वत्र वितता वर्तते। सा वास्तविकी वा न वेति न जानीमः, परन्तु सा विख्याता इयं सा कथा।
भारविः यस्य कविता अर्थगौरव गुणोपेतेति सर्वत्रोक्ता सः अतिदरिद्रः आसीत्। गृहे दैनन्दिनकार्याणामपि यदपेक्षितवस्तूनि तानि अर्जितुं तेन न शक्यत। अतः प्रतिदिनम् अन्वहं सः पत्न्या भर्त्सितः एव आसीत्। भर्ता भर्त्सितो वा निन्दितः, विगर्हितो वा निन्दितः इत्यर्थः। पत्नी निन्दाभाक् अभूत् सः। एकदा यदातीव निमग्नः आसीत् सः कविताविरचनायां, तदा अत्यधिककोपाविष्टा पत्नी तं व्यनिन्दत्। सर्वथा त्वं निष्प्रयोजनं, त्वया सप्रयोजनं किमपि न कृतं गृहे। सर्वाणि कर्माणि त्वदीयानि निष्फलारम्भान्येव। धनार्जने न किमपि कृतं। धनार्जनाय त्वया किं सुखं लेभे जीवने। पतित्वानर्होऽसि इत्येवं सा निन्दन्ती आसीत्। सोढुमशक्नुवान् सः गृहात् बहिर्गत्वा अस्माभिः धनलेशो वा किञ्चिदपि अधुना अर्जनीयम् अस्माभिः इति विनिश्चित्य सः गृहात् प्रातिष्ठत। वाणिज्यकर्मस्थले किमपि करिष्यामः इति कृतनिश्चयः सः आपणानि प्रति अजिगमिषत्। परन्तु मध्ये मार्गे कस्यचन सरसस्तीरे सरसः सौन्दर्येण आकृष्टमनाः कविः तत्रैवोपविश्य मनसः सद्यो जातं श्लोकं तत्र तीरस्थात् शाखिनः पतिते पत्रे सः लेखितुं प्रारभत। तं सावधानं श्लोकं विलिखन्तं कविनं तत्र मार्गे आगच्छन् राजा, सपरिवारम् आगच्छन् राजा, सेनया साकम् आगच्छन् स राजा, तद्देशस्य अधिपतिः कविं दृष्ट्वा स्वभटमेकं सम्प्रेष्य तत्कविम् आह्वय इत्यादिशत्। सोऽपि सैनिकः कविमुपसृत्य राजा त्वमाह्वयति, राजानस्त्वमाह्वयन्ति इति तम् आनयत् राज्ञः समीपम्। राजापि कविनमित्युक्तं तदनुचितं कविम् इति पूर्वत्र द्वितीयायाम्। इदानीं कविं दृष्ट्वा राजा तद्धस्ते वर्तमानं पत्रम् अपृच्छत्। तस्मात् तद् गृहीत्वा तस्य विलिखितम् अत्यद्भुतं श्लोकं प्रपठ्य राजा अत्यधिक
हृष्टः आसीत्। त्वया मे सभा अलङ्करणीया, अतः राज्यगृहं प्रत्यायाहि इति कविम् आदिश्य सः प्रासादं प्रति निवृत्तः। कविरपि तत्र जिगमिषुरेव, परन्तु तस्य वस्त्रं, तस्य आकृतिरेव अतीव मलिना अभूत्। अतः अमन्दशोकेन सह किमपि अनर्जित्वा गृहमेव गृहं प्रत्येव न्यवर्तत। कामं पुनः पत्न्या निन्दापात्रः सः, पत्न्याः निन्दां प्राप्तुम्। राज्ञः गृहे स राजा पौनःपुन्येन तदेव श्लोकं पठित्वा तमेव स्मृत्वा हर्षेण परिप्लुतः, अयमेव श्लोकः मया प्रतिदिनं प्रातः स्मरणीयः इति दृढनिश्चयः तन्मञ्चस्य प्रान्ते, हेम्ना निर्मिते मञ्चप्रान्ते तच्छ्लोकं मुद्रितमकार्षीत्। अतः प्रतिदिनं सः उत्थाय अक्ष्णोः पथि पतितं तं श्लोकमेव प्रप्रथमं तेन तच्छ्लोकः एव आनुसन्धीयत। अक्षिभ्यां व्यमृशत्तच्छ्लोकमेव। इत्येवं तस्य स्मृतौ वर्तमानेषु बहुषु कार्येषु, राज्यकार्येषु, परिवारकार्येषु, अन्तःपुरकर्मसु, अन्तःपुरवाञ्छासु, पुत्राद्यागामि वंशवर्धक उचितपात्रान्वेषणादि कार्येषु च अयं श्लोकः प्रथमस्मृतः आसीत् तेन राज्ञा। कस्माच्चन कालात् अनन्तरम् एकदा सः राजा मृगयार्थं वनमगात्। सेनस्थैर्भटैः सेवकैश्च साकं वनं गत्वा तत्र कटकानि निर्माय कटकानि प्रकल्प्य तत्रैव आवसद् राजा। किन्तु एकदा पत्नीं दिदृक्षुः सह रहसि कटकं सेनां कटकस्थां तत्रैव विहाय सः समीपेव वर्तमानं राज्यान्तःपुरं प्रति अश्वारूढः प्रातिष्ठत। प्रतस्थे तत्र गत्वा पत्न्याः उत्साहम् आश्चर्यं च वर्धितुमिच्छुः सः शनैः निःशब्दं स्वप्रकोष्ठं प्राविशत्। तत्र पत्न्याः समीपं गते राजनि मञ्चे शय्यायां स्वकान्तायाः स्वप्रीति पात्ररूपायाः पत्न्याः समीपे अन्यमेकं पुरुषं निषण्णं
प्रेक्ष्य क्षणं चकितः स राजा अपरे क्षणे ततः अनन्तरे क्षणे रुषापूरितः रुषाभिहतः स राजा कोशात् स्वखड्गं समुद्दध्रे तं युवानं मंचे शयानं तद् यौवनभावं दशास्थं युवानं पुरुषं हन्तुमिच्छा हन्तुं निश्चितः स राजा असीना सहसा शय्यां प्रति सन्धाव्यागच्छत् किन्तु क्षणं तस्य दृष्टिः पूर्वं तत्र मुद्रिते श्लोके अपतत्। तद्दृष्ट्वा तमेकदा एकवारं तच्छ्लोकं पठित्वा मनसा तद्विमृश्य तस्य अर्थं च स्मृत्वा क्षणे तद्विचार्य दीर्घकाल विचारफलरूपतया राजा तस्मिन् क्षणे श्लोकेन शान्तः अभूत्। अतः तेनैव शान्तेन पत्नीम् उत्थाप्य कोऽयं पुरुषः मदभावे त्वन्निकटे शयते इत्यपृच्छत्। सापि पत्नी प्रत्युवाच, पते अयमेव स्वामिन् अयमेव अस्माकम् आवयोः पुत्रः यः तद्बाल्ये एव चोरैः जुष्टः आसीत्। पुरैव योऽयम् अपहृतः अस्मभ्यं स एव इदानीं पुनरागतः इत्युवाच सा। तच्छ्रुत्वा अत्यानन्दितान्तःकरणः स राजा अमितहृष्टः सः आनन्दानन्दः पुत्रं तमुत्थाप्य तं दीर्घश्लेषं कृत्वा तद् हर्षभरेण गुरुणा सह आनन्दाश्रुम् अक्ष्णोर्विमुच्य पूर्वं नष्टपुत्रेण इदानीं संयोजितः सः पुरा सरसस्तीरे
दैववशेन मिलितं तं कविं मनसा नमश्चक्रे। ततः दिवा सेनकैः भटैः मन्त्रिभिश्च तं कविम् अन्वेष्टुं सः प्रैषयत्। तेऽपि भारवीं राज्यसभाम् आनयन् तत्र बहुमूल्यैः आभरणैः बहुविध हेमादि बहुविधवस्तुभिः महता धनेन च तं सममानयत् राजा। इतीयं कथा भारवेः किरातार्जुनीयस्य प्रस्तावनायां सर्वेषु पुस्तकेषु नूनं दत्ता भवेत्। भारवेरार्थगौरवम् इति विशेषणगुणं तस्य यथा कालिदासस्य उपमा कालिदासस्य इत्युक्तं तथैव भारवेः अर्थगौरवम् इति। अर्थस्य गौरवं नाम गाढता। तत्र भारवे श्लोकेषु अयं विषयः अयम् अंशः प्रमुखः इति मद्गुरुणा अनेकशः उच्यते यत् तत्र वर्तमानेषु पदेषु यद्येकमपि पदं तस्मात् एकस्यापि पदस्य स्थाने यद्यन्यत् पदं तत्र न्यस्यते तर्हि तस्य अर्थस्य औचित्यं बाध्यते। तत्र अर्थस्य गाढबन्धत्वं वर्तेत इति वक्तुं प्रभवामः। यथा शब्दानां गाढबन्धत्वम् ओजः इति गुणो वर्तते तथैव अर्थस्य तत्र गौरवं नाम पठिते गुप्ताः अर्थाः अनेक तत्र ज्ञानपथम् आयान्ति। तत्र किरातार्जुनीयस्य प्रथमे एव सर्गे राज्यनीतिविषयाः अनेके तत्र निगदिताः। अतः तत् पठितुं सर्वे अभिलषन्ति नूनं। न केवलं कस्यचन राज्ञः प्रेम्णः कथा, कस्यचन राज्ञः सपत्नीकस्य विहितपरिणयस्य राज्ञः अन्यस्यां स्त्रियां तस्य अंकुरित प्रेम्णः कथा न केवलं, किन्तु अर्जुनः यथा कठोरं तपस्तप्त्वा शिवेन युध्यमानः अन्ततः पाशुपतास्त्रं लभते इति कथायाः इत्येव कथा। परन्तु तत्र आदौ युधिष्ठिरेण प्रेषितः वनेचरः ब्रह्मचारी वेषेण ब्रह्मचारी इति
मिषेण सह दुर्योधनस्य पालनीं विदित्वा विज्ञाय पुनः वने वर्तमानाय युधिष्ठिराय वार्ताम् अर्पयति। अतः राज्यतन्त्रसम्बन्धिनो विषयाः अनेके तत्र बोधिताः। अतः अनेकशः पठितोऽपि सः ग्रन्थः स्वरसो भवेत्।